ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। प्रथमस्कन्ध प्रथमोऽध्यायः। हरिश्रीगणपतये नमः। अविघ्नमस्तु गुं गुरुभ्यो नमः। गं गणपतये नमः। सं सरस्वत्यै नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। जन्मादस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यः सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा। धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोचितकैतवोऽत्र परमो निर्मत्सराणां सदा। वेद्यं वास्तवमत्र वस्तु शिवतं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः। सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुगमुखादमृतद्रवसंयुतं। पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषय शौनकादयः। सत्रं स्वर्गाय लोकाय सहस्रसममासदा। त एकदा तु मुनयः प्रातर्हुदहुदाग्नयः। सत्कृतं सूदमासीनं पप्रच्छुरितमातरात्। ऋषयवोचुः त्वया खलु पुराणानि सेदिहासानि चानघ। आख्यादान्यप्यधीतानि धर्मशास्त्राणि यानुत। यानि वेदविदां श्रेष्ठो भगवान् बादरायणः। अन्ये च मुनयः सूदपरावरविदो विदुः। वेत्थत्वं सौम्यतः सर्वं तत्त्वतस्तदनुग्रहात्। भ्रूयो स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत। तत्र तत्राञ्जसायुष्मन् भवता यद्धि निश्चितम्। पुंसामेकान्ततः श्रेयस्तन्न शंसितुमर्हसि। प्रायेणाल्पायुषः सभ्यकलावस्मिन् युगे जनाः। मन्दासु मन्दमदयो मन्दभाग्या ह्युपद्रुताः। भूरिणी भूरि कर्माणि श्रोतव्यानि विभागशः। अदसाधोऽत्र यत्सारं समुद्धृत्य मनीषया। ब्रूहि न श्रद्धदानानां येनात्मा सम्प्रसीदति। सूत जानासि भद्रं ते भगवान् सात्वतां पतिः। देवक्यां वसुदेवस्य जातो यस्य च येषया। तन्न शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुं। यस्यावतारो भूतानां क्षेमाय च भवाय च। आपन्न संस्मृतिं घोरां यन्नाम विवशो गृह्णन्। ततः सद्यो विमुच्येत यद्भिभेदि स्वयं भयम्। यत्पादसंश्रयासूत मुनया प्रशमायनाः। सद्यः पुनन्द्युपस्पृष्टा स्वर्धुन्यापोऽनुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेढ्यकर्मणः। शुद्धिकामो न शृणुयादृशः कलिमलापहम्। तस्य कर्माणुधाराणि परिगीतानि सूरिभिः।
ब्रूहि न श्रद्धदानानां लीलया दधदकलाः अधाख्या हि हरिर्धीमन् अवतारकथाशुभाः लीला विदधद स्वैरमीश्वरस्यात्ममायया वयं तु न विदृप्याम उत्तमश्लोकविक्रमे यत्शृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः तुं नः सन्दर्शितो धात्रा दुस्तरं निस्तितीर्षदाम् कलिं सत्त्वहरं पुंसां कर्णधारयिवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामधुनोपेदे धर्मकं शरणं गतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने प्रथमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।